परमात्मने नमः श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः श्रीभगवान् उवाच ऊर्ध्वमूलमधाशाखमसतं प्रारभ्यं छन्दांसि यस्य पर्णानि व्यस्तं वेदसवेदविद् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालः अधश्च मूलानि निसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमसिह तथोपलभ्यते नान्तु न चाति न तु सम्प्रतिष्ठा अश्वथमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा ततः परं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसिद्धा पुराणे निर्माणमोहादितसङ्गदोषा अध्यात्मनित्यव्यं विनिवृत्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्त्य मूढा परमोद्यं तत् न तु भ्रासयते सूर्यो न साङ्को न पावकः गत्वा निवर्तन्ते तदाम परमं मम हिवांसो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि करिष्यति शरीरं यदवाप्नोति यचापीत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धा निवासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनस्सायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्तात्मन्नवस्थितं यतन्तोपेक्षितात्मानो नैनं पश्यन्ति चेतसः यदा दित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि अचानो तत्तेजो विधिमामकं गा विश्य च भूतानि धारयामि अमोजसा पूषामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूता प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पञ्चामिन्नं चतुर्विधं सर्वस्य चामिति सन्निविष्टो मतस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरस्ताक्षर एव च क्षरः सर्वाणि भूतानि कूतस्थोक्षर उच्यते उत्तमपुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विभर्त्या व्ययेश्वरः यस्मात् क्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मिन् लोके वेदे च प्रसिद्धः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां स्वभावेन भारत इति गुह्यतमं शास्त्रमिदम् उक्तं मया नः एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वेऽपि वस्वामि तमेत देव गोविन्द दामोदर महाधवेति ज्ञेयं गीतानां सहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं ध्येयं दीनजनाय च वितं भज गोविन्दं गोविन्दं भज मूढमते ॐ नमो भगवते वासुदेवाय अथ चतुश्लोकी भागवतं श्रीभगवान् वाच ज्ञानं परम गुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाण गदितं मया यावानहं यथाभावो यद्रूप गुणकर्मकात् तथैव तत्विज्ञानम् अस्तुते मदनुग्रहात् अहमेवासमे वाग्रीन्नान्यदे सदसद् परं प्रसादं यदेतच्च योऽवशिष्ये तसोऽस्म्यहं ऋतेथमे प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायं यथा भासो यथा तम यथा महान्ति भूतानि भूतेषु चावचेषु नु प्रविष्टानि प्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञासीं तत् जिज्ञासुनात्मन अन्वयभिद्रेकाव्यं यत्स्यात् सर्वत्र सर्वदा एतन्मतं समातिष्ठ परमेण समाधिना भवान् कल्पविकल्पेषु न विमोह्यति कश्चिद् अशोच्यानन्नशोचस्तु प्रज्ञापादांश्चभाष्यसे गतासु न गतासुश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नाशं न तु नेमे जनाधिपा न चैव न भविष्याम सर्वे वयमतः परं जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्माद् परिहारेऽर्थे न त्वं शोचितुमर्हसि क्लव्यमास्मगमः पाथ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप क्वचिदेता श्रुतं पाथ त्वयिकाग्रेण चेतसा क्वचिदज्ञानसम्मोह प्रणष्टस्ते धनञ्जय नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान् मयाचित् स्थितोऽस्मि गतसन्देह करिष्ये वचनं तव वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो पराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहे
Nainam chindanti shastrani, nainam dahati pavaka, nacainam kilayantyapo, naso sayati maruta, achedio yamada, hyo yamakle dio swashe vacha, nitisarvagata stano, rachalo yam sanatana, najayate, mriate vakadachi, nayam bhutva, bhavitava, nabuya, ajo nitihasasato yam purano, nahanete, hanimane, sarire. इनै ब्रह्म वाक्यका साथ दाजुहरूलाई सादर भावपूर्ण श्रद्धाञ्जली अर्पण गर्दछु छैनन् आज उनी मरुन्छु नहुला भोलि म मेरा रुनन् पृथ्वी मर्दछ परसियो पिलपिले ताराहरू तेरुनन् सारा निष्ठुर नासको पछि यहाँ आएर परुन्छ हे नासैलाई सिर्जना सब भने रोएर के हुन्छ हे जन्मेकाको मरण र त्यसको जन्म अवश्य छ विश्वप्रति जसको रोक्ने छैन उपाय गर्छौ तिमी किन शोक अति जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च तस्मात् परिहारेऽर्थे न त्वं शोचितुमर्हसि ॐ शान्तिः शान्तिः शान्ति